श्रीमद्वाल्मीकि रामायणं युद्धकाण्डम् 41 सर्गः। अथ तस्मिन् निमित्तानि दृष्ट्वा लक्ष्मणपूर्वजः सुग्रीवं सम्परिष्वज्य रामः वचनमब्रवीत्। असम्मन्त्रय मया सार्धं तद् इदं साहसं कृतम्। एवं साहसयुक्तानि न कुर्वन्ति जनेश्वराः। संशये स्थाप्य मां च इदं बलं च इमं विभीषणं कष्टं कृतमिदं वीर साहसं साहसप्रिय। इदानीं मा कृता वीर एवं विधम् अरिन्दम त्वयि किञ्चित् समापन्ने किं कार्यं सीतया मम भरतेन महाबाहो लक्ष्मणेन यवियसा शत्रुघ्नेन च शत्रुघ्न स्वशरीरेण वा पुनः त्वयि च अनागते पूर्वम् इति मे निश्चिता मतिः। जानन्तश्चापि ते वीर्यं महेन्द्रवरुणोपम हत्वा अहं रावणं युद्धे स पुत्रबलवाहनम् अभिषिच्य च लङ्कायां विभीषणम् अथापि च भरते राज्यम् आरोप्य त्यज्य देहं महाबल। तम् एवं वादिनं रामं सुग्रीवः प्रत्यभाषत। तव भार्या अपहर्तारं दृष्ट्वा राघव रावणं मर्शयामि कथं वीर जानन् विक्रममात्मनः। इत्येवं वादिनं वीरम् अभिनन्द्य च राघवः लक्ष्मणं लक्ष्मीसम्पन्नम् इदं वचनमब्रवीत्। परिगृह्य उदकं शीतं वनानि फलवन्ति च बलौघं संविभज्य इमं व्यूह्य तिष्ठाम लक्ष्मण। लोकक्षयकरं भीमं भयं पश्यामि उपस्थितं निबर्हणं प्रवीराणां रुच्च वानरराक्षसां वाताहि परुषं वान्ति कम्पते च वसुन्धरा। पर्वताग्राणि वेपन्ते नदन्ति धरणीधराः मेघाः कव्यादसङ्काशाः परुषा परुषस्वराः क्रूराः क्रूरं प्रवर्षन्ते मिश्रं शोणितबिन्दुभिः। रक्तचन्दनशङ्काशाः सन्ध्या परमदारुणा ज्वलच्च निपतति एतत् आदित्यात् अग्निमण्डलम्। आदित्यम् अभिभाष्यन्ति जनयन्तः महद्भयं दीनादीनस्वरा घोरा अप्रशस्ता मृगद्विजाः। रजन्याम् अप्रकाशश्च सन्तापयति चन्द्रमाः कृष्णरक्तांशुपर्यन्तः यथा लोकस्य संक्षये ह्रस्वः रूक्षो अप्रशस्तश्च परिवेशः सुलोहितः। आदित्यमण्डले नीलं लक्ष्मण दृश्यन्ते न यथावच्च नक्षत्राणि अभिवर्तते। युगान्तम् इव लोकस्य पश्य लक्ष्मणशंसति। काकाः श्येनास्तथा गृध्राः नीचैः परिपतन्ति च। शिवाश्चापि अशुभा वाचः प्रवदन्ति महास्वनाः। शैलैः शूलैश्च खड्गैश्च विमुक्तैः कपिराक्षसैः भविष्यति आवृता भूमिः मांसशोणितकर्दमा। क्षिप्रम् अद्य दुरादर्शां पुरीं रावणपालिताम् अभियाम जवेन एव सर्वतो हरिभिः वृताः। इत्येवं तु वदन् वीरः लक्ष्मण अग्रजः तस्मात् अवातरत् शीघ्रं पर्वताग्रात् महाबलः। अवतीर्य तु धर्मात्मा तस्मात् शैला च राघवः परैः परमदुर्दर्शं ददर्श बलम् आत्मनः। सन्नह्य तु स्वसुग्रीवः कपिराजबलं महत्। कालज्ञः राघवः काले संयुगाय अभ्यचोदयत्। ततः काले महाबाहुः बलेन महतावृतः प्रस्थितः पुरतो धन्वी लङ्काम् अभिमुखः पुरीं। तं विभीषणसुग्रीवौ हनुमान् जाम्बवान् नलः ऋक्षराजः तथा नीलः लक्ष्मणश्च अन्वयुः तदा। ततः पश्चात् सुमहति प्रतनऋक्षवनौकसां प्रच्छाद्य महतीं भूमिम् अनुयाति स्म राघवं। शैलशृङ्गानि शतशः प्रवृद्धांश्च महीरुहान् जगृहुः कुञ्जरप्रख्याः वानराः परवारणाः। तौ तु अदीर्घेण कालेन भ्रातरौ रामलक्ष्मणौ रावणस्य पुरीं लङ्काम् आसेदतुः। अरिन्दमौ पताकामालिनीं रम्याम् उद्यानवनशोभितां चित्रवप्रां सुदुष्प्रापाम् उच्चैः प्राकारतोरणां। तां सुरैरपि दुर्दर्शां रामवाक्यप्रचोदिताः यथा निदेशं सम्पीड्य न्यविशन्त वनौकसः। लङ्कायाः तु उत्तरद्वारं शैलशृङ्गम् इव उन्नतं। रामः सह अनुजः धन्वी जुगोपसरुरोध च लङ्काम् उपनिविष्टः तु रामः दशरथात्मजः लक्ष्मण अनुचरः वीरः पुरीं रावणपालिताम्। उत्तरद्वारम् आसाद्य यत्र तिष्ठति रावणः न अन्यः रामात् हि तद्वारं समर्थः परिरक्षितुं। रावण अधिष्ठितं भीमं वरुणेन इव सागरम् स आयुधैः राक्षसैर्भीमैः अभिगुप्तं समन्ततः। लघूनां त्रासजननं पातालम् इव दानवैः विन्यस्तानि च योधानां बहूनि विविधानि च ददर्श आयुधजालानि तथैव कवचानि च
पूर्वं तु द्वारमासाद्य नीलः हरिचमूपतिः अतिष्ठत् सखमैन्देन द्विविधेन च वीर्यवान् अङ्गदः दक्षिणद्वारं जग्राह सुमहाबलः ऋषभेण गवाक्षेण गजेन गवयेन च हनुमान् पश्चिमद्वारं ररक्ष बलवान् कपिः प्रमाति प्रगसाभ्यां च वीरैः अन्यैश्च सङ्गतः मध्यमे च स्वयं गुल्मे सुग्रीवः सम् अतिष्ठतः सह सर्वैः हरिः श्रेष्ठैः सुपर्णभवनोपमैः वानराणां तु षट्त्रिंशत्कोट्यः प्रख्यातयुतपाः निपीड्य उपनिविष्टाश्च सुग्रीवः यत्र वानरः शासनेन तु रामस्य लक्ष्मणः स विभीषणः द्वारे द्वारे हरीणां तु कोटिः न्यवेशयत् पश्चिमेन तु रामस्य शुशेनः सहजाम्बवान् अदूरात् मध्यमे गुल्मे तस्थौ बहुबलानुगः ते तु वानरशार्दूलाः शार्दूला इव दंशिनः गृहीत्वा दुर्मशैलाग्रान् हृष्टाः युद्धाय तस्तिरे सर्वे विकृतलाङ्गूलाः सर्वे दंष्ट्रनखायुधाः सर्वे विकृतचित्रांगाः सर्वे च विकृताननाः दशनागबलाः केचित् दशगुणोत्तराः केचित् नागसहस्रस्य बभूवुः तुल्यविक्रमाः सन्ति च ओगबलाः केचित् शतगुणोत्तराः अप्रमेयबलाश्च अन्ये तत्र आसन् हरियूतपाः अद्भुतश्च विचित्रश्च तेषाम् आसीत् समागमः तत्र वानरसैन्यानां शलभानाम् इव उद्गमः परिपूर्णमिव आकाशं सम्पूर्णेव च मेदिनी लङ्काम् उपनिविष्टैश्च सम्पतद्भिश्च वानरैः शतसहस्राणां पृथनऋक्षवनौकसां लङ्काद्वाराणि उपजग्मुः अन्ये योद्धुं समन्ततः आवृतः स गिरिः सर्वैः तैः समन्तात् प्लवङ्गमैः अयुतानां सहस्रं च पुरीं ताम् अभ्यवर्तत वानरैर्बलवद्भिश्च बभूव द्रुमपाणिभिः सर्वतः संवृता लङ्का दुष्प्रवेशापि वायुना राक्षसा विस्मयं जग्मुः सहसा निपीडिताः वानरैर्मेघशङ्काशैः शक्रतुल्यपराक्रमैः महाशब्दः अभवत् तत्र बलौघस्य अभिवर्ततः सागरस्य इव भिन्नस्य यथा स्यात् सलिलस्वनः तेन शब्देन महता स प्रकारात् स तोरणा लङ्का प्रचलिता सर्वा स शैलवनकानना रामलक्ष्मणगुप्ता स सुग्रीवेण च वाहिनी बभूव दुर्दर्शतरा सर्वैः अपि सुरासुरैः राघवः सन्निवेश्य एवं स्वसैन्यं रक्षसां वदे सम्मन्त्र्य मन्त्रिभिः सार्धं निश्चित्य च पुनः आनन्तर्यम् अभिप्रेप्सुः क्रमयोगार्थतत्त्ववित् विभीषणस्य अनुमते राजधर्मम् अनुस्मरन् अङ्गदं वालितनयं समाहूय इदमब्रवीत् गत्वा सौम्य दशग्रीवं ब्रूहि मद्वचनात् कपे लङ्घयित्वा पुरीं लङ्कां भयं त्यक्त्वा गतव्यतः भ्रष्टश्रीकं गत ऐश्वर्यं मुमूर्षा नष्टचेतनं ऋषीणां देवतानां च गन्धर्व अप्सरसां तथा नागानाम् अथ यक्षाणां राज्ञां च रजनीच्छर यच्छ पापं कृतं मोहात् अविलिप्तेन राक्षस नूनं ते विगतो दर्पः स्वयंभू वरदानजः तस्य पापस्य सम्प्राप्ता व्युष्टिः अद्य दुरासदा यस्य दण्डधरः ते अहं दार आहरणकर्षितः दण्डं धारयमाणस्तु लङ्काद्वारे व्यवस्थितः पदवीं ते देवतानां च महर्षीणां च राजर्षीणां च सर्वेषां गमिष्यसि युधिस्थिरः भलेन येन वै सीता मायया राक्षस अधम माम् अतिक्रमयित्वा त्वं हृतवान् तन्निदर्शय आरक्ष इमं लोकम् राक्षसम् इमं लोकं कर्ता अस्मि निशितैः शरैः न चेत् शरणम् अभ्येषि ताम् आधायतु मैथिलीं धर्मात्मा राक्षसश्रेष्ठः सम्प्राप्तो अयं विभीषणः लङ्का ऐश्वर्यम् इदं श्रीमान् ध्रुवं प्राप्नोति अकण्टकं न हि राज्यम् अधर्मेण भोक्तुं क्षणमपि त्वया शक्यं मूर्खसहायेन पापेन अविदितात्मना युध्यस्व मां धृतिं कृत्वा शौर्यम् आलम्ब्य राक्षस मत्सरैः त्वं रणे शान्तः ततः पूतः भविष्यसि यदि आविश्वविशसि लोकान् स्त्रीन् पक्षीभूतः निशाचर मम चक्षुपथं प्राप्य न जीवन् प्रति अस्यसि ब्रवीमि त्वां हितं वाक्यं क्रियताम्
और्ध्वदेहिकं सुदृष्टा क्रियतां लङ्का जीवितं ते मयि स्थितम् इत्युक्तः स तु तारेयः रामेण अक्लिष्टकर्मणा जगाम आकाशमाविश्य मूर्तिमान् इव हव्यवाट् सः अतिपत्य मुहूर्तेन श्रीमान् रावणमन्दिरं ददर्श आसीनम् अव्यग्रं रावणं सचिवैः सह ततस्तस्य अविदूरेण निपत्य हरिपुङ्गवः दीप्त अग्निसदृशः तस्थौ अङ्गदः कनकाङ्गदः ताद् रामवचनं सर्वम् अद्य उद्धरिष्यामि त्वां ऋषीणां च कण्टकं विभीषणस्य च ऐश्वर्यं भविष्यति हते त्वयि न चेत् सत्कृत्य वैदेहीं प्रणिपत्य प्रदास्यसि इत्येवं परुषं वाक्यं ब्रुवाणः हरिपुङ्गवे अमर्षवशमापन्नः निशाचरगणेश्वरः ततः स रोषम् आपन्नः शशास सचिवान् तदा गृह्यताम् इति दुर्मेधा वध्यताम् इति च असकृत् रावणस्य वचः श्रुत्वा दीप्त अग्निमिव तेजसा जगृहुः तं ततो घोराः चत्वारः रजनीचराः ग्राहयामास तारेयः स्वयम् आत्मानमात्मवान् बलं दर्शयितुं वीरः यातु दानगणे तदा स तान् बाहुद्वय आसक्तान् आधाय पथगानिव प्रसादं शैलसङ्काशम् उत्पपात अङ्गदः तदा तस्य उत्पतनवेगेन निर्धूताः तत्र राक्षसाः भूमौ निपतिताः सर्वे राक्षसेन्द्रस्य पश्यतः ततः प्रासादशिखरं शैलशृङ्गमिव उन्नतं चक्राम राक्षसेन्द्रस्य वालिपुत्रः प्रतापवान् पपाल च तदा आक्रान्तं दशग्रीवस्य पश्यतः पुरा हिमवतः शृङ्गं वज्रेण एव विदारितं भुङ्क्त्वा प्रासादशिखरं नाम विश्राव्य च आत्मनः विनद्य सुमहानादम् उत्पपात विहाय सा व्यथयन् राक्षसान् सर्वान् हर्षयन् चापि वानरान् स वानराणां मध्ये तु रामपार्श्वम् उपागतः रावणः तु परं चक्रे क्रोधं प्रासाददर्शनात् विनाशं च आत्मनः पश्यन् निःश्वासपरमो अभवत् रामः तु बहुभिः हृष्टैः विनदद्भिः प्लवङ्गमैः मृतः रिपुवद आकाङ्क्षी युद्धाय एव अभ्यवर्तत सुषेणः तु महावीर्यः गिरिकूट उपमः हरिः बहुभिः संवृतः तत्र वानरै कामरूपिभिः स तु द्वाराणि संयम्य सुग्रीववचनात्कपिः पर्यक्रामते दुर्दर्शः नक्षत्राणीव चन्द्रमा तेषाम् अक्षौहिणी शतं समवेक्ष्य वनौकसां लङ्काम् उपनिविष्टानां सागरं च अभिवर्तताम् राक्षसा विस्मयं जग्मुः त्रासं जग्मुः तथा अपरे समरे हर्षात् हर्षमेव उपपेदिरे कृष्णं हि कपिभिः व्याप्तं प्राकार परिकान्तरं ददृशु राक्षसाः दीनाः प्राकारं वानरीकृतं हाहाकारम् अकुर्वन्तः राक्षसाः भयमागताः तस्मिन् महाभीषणके प्रवृत्ते कोलाहले राक्षसराजयोधाः प्रगृह्य रक्षांसि महा आयुधानि युगान्तवाता इव संविचेरुः इति श्रीमद्रामायणे वाल्मीकि आदिकाव्ये युद्धकाण्डे 41 सर्गः सीतारामाभ्यां नमः 42 सर्गः ततस्ते राक्षसाः तत्र गत्वा रावणमन्दिरं न्यवेदयन् पुरीं रुद्धां रामेण सह वानरैः रुद्धां तु नगरीं श्रुत्वा जातक्रोधो निशाचरः विधानं द्विगुणं कृत्वा प्रासादं चापि अरोहत स ददर्श वृतां लङ्कां स शैलवनकाननाम् असङ्ख्यैः हरिगणैः सर्वतः शुद्धकाङ्क्षिभिः स दृष्ट्वा वानरैः सर्वैः वसुधां कपिलीकृतां कथं क्षपयितव्याः स्युः इति चिन्तापरो अभवत् स चिन्तयित्वा सुचिरं धैर्यमालम्ब्य रावणः राघवं हरियूतांश्च ददर्श आयतलोचनः राघवः सह सैन्येन मुदितः नाम पुप्लुवे लङ्कां ददर्श गुप्तां वै सर्वतो राक्षसैर्वृतां दृष्ट्वा दाशरथिः लङ्कां चित्रध्वजपताकिनीं जगाम सहसा सीतां दूयमानेन चेतसा अत्र सा मृगशावाक्षी मत्कृते जनकात्मजा पीड्यते शोकसन्तप्ता कृशा स्थण्डिलशायिनी निपीड्यमानां धर्मात्मा वैदेहीम् अनुचिन्तयन् क्षिप्रम् आज्ञापयत् रामः वानरान् द्विषतां वदे एवमुक्ते तु वचसि रामेण अक्लिष्टकर्मणा सङ्घर्षमाणाः प्लवगाः सिंहनादैः अनादयन् शिखरैः विकिरां एतां
लङ्कां मुष्टिभिः एव वा इति स्म ददिरे सर्वे मनांसि हरियूतपाः उद्यम्य गिरिशृङ्गाणि महान्ति शिखराणि च तरुंश उत्पाट्य विविधान् तिष्ठन्ति हरियूतपाः प्रेक्षतः राक्षसेन्द्रस्य तानि अनीकानि भागशः राघवप्रियकामार्थं लङ्काम् आरुरुहुः तदा ते ताम्रवक्त्राः खेमाभाः रामार्थे त्यक्तजीविताः लङ्कामेव अभ्यवर्तन्त सालभूधरयोधिनः ते द्रुमैः पर्वताग्रैश्च मुष्टिभिश्च प्लवङ्गमाः प्राकार अग्राणि असङ्ख्यानि ममन्तुः तोरणानि च परिकान् पूरयन्तश्च प्रसन्न सलिलाशयान् पांसुभिः पर्वताग्रैश्च तृणैः काष्ठैश्च वानराः ततः सहस्रयूताश्च कोटियूताश्च यूतपाः कोटियूतशताश्च अन्ये लङ्काम् आरुरुः तदा काञ्चनानि प्रमर्दन्तः तोरणानि प्लवङ्गमाः कैलासशिखर अग्राणि गोपुराणि प्रमथ्य च अप्लवन्तः प्लवन्तश्च गर्जन्तश्च प्लवङ्गमाः लङ्कां ताम् अभिधावन्ति महावारणसन्निभाः जयति उरुबलः रामः लक्ष्मणश्च महाबलः राजा जयति सुग्रीवः राघवेण अभिपालितः इत्येवं घोषयन्तश्च गर्जन्तश्च प्लवङ्गमाः अभ्यधावन्तलङ्कायाः प्राकारं कामरूपिणः वीरबाहुः सुबाहुश्च नलश्च पनसस्तदा निपीड्य उपनिविष्टाः ते प्राकारं हरियूतपाः एतस्मिन् अन्तरे चक्रुः स्कन्दावार निवेशनं पूर्वद्वारं तु कुमुदः कोटिभिः दशभिः वृतः आवृत्य बलवान् तत्सौ हरिभिः जितकाशिभिः सहायार्थे तु तस्य एव निविष्टः प्रगसः हरिः पनसश्च महाबाहुः वानरैः अभिसंवृतः दक्षिणद्वारमासाद्य वीरः शतबलिः कपिः आवृत्य बलवान् तस्थौ 20 कोटिभिः वृतः सुषेणः पश्चिमद्वारं गत्वा तारापिताबली आवृत्य बलवान् तस्थौ कोटिभिः आवृतः उत्तरद्वारमागम्य रामः सौमित्रिणा सह आवृत्य बलवान् तस्थौ सुग्रीवश्च हरीश्वरः गोलाङ्गूलः महाकायः गवाक्षः भीमदर्शनाः वृतः कोठ्या महावीर्यः तस्थौ रामस्य पार्श्वतः रुक्षाणां भीमकोपानां धूम्रः शत्रुनिबर्हणः वृतः कोठ्या महावीर्यः तस्थौ रामस्य पार्श्वतः सन्नद्धः तु महावीर्यः गदापाणिभिः विभीषणः वृतः यत्तैस्तु सचिवैः तस्थौ यत्र महाबलः गवाक्षो गवयः शरवो गन्धमादनः समन्तात् परिधावन्तः ररक्षुः हरिवाहिनीं ततः कोपपरीतात्मा रावणः राक्षसेश्वरः निर्याणं सर्वसैन्यानां द्रुतम् आज्ञापयत्तदा एतच्छ्रुत्वा तदा वाक्यं रावणस्य मुख ईरितं सहसा भीमनिर्घोषम् उद्गुष्टं रजनीचरैः ततः प्रबोधिता बेर्यः चन्द्रपाण्डुरपुष्कराः हेमकोणैः अभिगताः राक्षसानां समन्ततः विनेदुश्च महाघोषाः शङ्काः शतसहस्रशः राक्षसानां सुघोराणां मुखमारुतपूरिताः ते बभुः शुभनीलाङ्गाः सशङ्खा रजनीचराः विद्युन्मण्डलसन्नद्धाः सबलाका इव अम्बुदाः निष्पतन्ति ततः सैन्याः हृष्टा रावणचोदिताः समये पूर्यमाणस्य वेगा इव महोदधेः ततो वानरसैन्येन मुक्तः नादः समन्ततः मलयपूरितो येन स सानुप्रस्थकन्दरः शङ्खदुन्दुभिनिर्घोषः सिंहनादः तरस्विनां पृथिवीं च अन्तरिक्षं च सागरं च अभ्यनादयत् गजानां ब्रह्मितैः सार्धं हयानां ह्रेषितैः अपि रथानां नेमिनिर्घोषैः रक्षसां वदनस्वनैः एतस्मिन्नन्तरे घोरः सङ्ग्रामः समपद्यत रक्षसां वानराणां च यथा देवासुरे पुरा ते गदाभिः प्रदीप्ताभिः शक्तिशूलपरश्वदैः निर्जग्नुः वानरान् सर्वान् कथयन्तः स्वविक्रमान् तथा वृक्षैः महाकायाः पर्वताग्रैश्च वानराः निजग्नुः तानि रक्षांसि नखैः दन्तैश्च वेगिनः राजा जयति सुग्रीव इति शब्दः महानभूत् राजन् जय जय इति उक्त्वा नामकथां ततः राक्षसास्तु अपरे भीमाः
प्राकारस्तामहीं गतान् वानरान् बिन्दिपालैश्च शूलैश्चैव व्यधारयन् वानरश्चापि संक्रुद्धाः प्राकारस्तान् महीं गताः राक्षसान् पातयामासुः कम् आप्लुत्य स्वबाहुभिः स सम्प्रहारस्तुमुलः मांसशोणितकर्दमः रक्षसां वानराणां च संबभूव अद्भुतोपमः। इति श्रीमद् रामायणे वाल्मीकि आदिकाव्ये युद्धकाण्डे द्विचत्वारिंशः सर्गः। सीतारामाभ्यां नमः। द्विचत्वारिंशः सर्गः। युध्यतां तो ततस्तेषां वानराणां महात्मनां रक्षसां संबभूव अथ बलरोषः सुदारुणः ते हयैः काञ्चन आपीडैः गजैश्च अग्निशिकोपमैः रथैश्च आदित्यसंकाशैः कवचैश्च मनोरमैः निर्ययु राक्षसा वीराः नादयन्तः दिशो दश राक्षसा भीमकर्माणः रावणस्य जयैषिणः वानराणाम् अपि चमोः बृहति जयमिच्छताम् अभ्यधावत तां सेनां रक्षसां घोरकर्मणां एतस्मिन् अन्तरे तेषाम् अन्योन्यम् अभिधावतां रक्षसां वानराणां च द्वन्द्वयुद्धम् अवर्तत अङ्गदेन इन्द्रजित्सार्धं वालिपुत्रेण राक्षसः अयुध्यत महातेजाः त्रयम्बकेन यथा अन्धकः प्रजङ्गेन च सम्पादिः नित्यं दुर्दर्शनः रणे जम्बुमालिनम् आरब्धः हनुमानपि वानरः सङ्गतस्तु महाक्रोधः राक्षसः रावणानुजः समरे तीक्ष्णवेगेन शत्रुघ्नेन विभीषणः तपनेन गजः सार्धं राक्षसेन महाबलः निकुम्बेन महातेजा नीलो अपि सम् अयुध्यत वानरेन्द्रस्तु सुग्रीवः प्रगसेन सुसङ्गतः समरे श्रीमान् विरूपाक्षेन लक्ष्मणः अग्निकेतुः सुदर्दर्शः रश्मिकेतुश्च राक्षसः सुप्तघ्नः यज्ञकोपश्च रामेण सह सङ्गताः वज्रमुष्टिश्च मैन्देन द्विविधेन अशनिप्रभः राक्षसाभ्यां सुघोराभ्यां कपिमुख्यौ समागतौ वीरः प्रतपनः घोरः राक्षसः रणदुर्धरः समरे तीक्ष्णवेगेन नलेन सम् अयुध्यत धर्मस्य पुत्रः बलवान् सुषेण इति विश्रुतः स विद्युन्मालिना सार्धम् अयुध्यत महाकपिः वानराश्च अपरे घोराः राक्षसैः अपरैः सह द्वन्द्वं समीयुः सहसा युद्ध्वा च बहुभिः सह तत्र आसीसु महद्युद्धं तुमुलं रोमहर्षणं रक्षसां वानराणां च वीराणां जयमिच्छतां हरिराक्षसदेहेभ्यः प्रभूता केशशाद्वलाः शरीरसङ्गाटवहाः प्रसुस्रुः शोणित आपगाः आजगान इन्द्रजित् क्रुद्धः वज्रेण इव शतक्रतुः अङ्गदं गदया वीरं शत्रुसैन्य विधारणं तस्य काञ्चन चित्राङ्गं रथं स अश्वं स सारथिं जगान गदया श्रीमान् अङ्गदः वेगवान् हरिः सम्पातिस्तु प्रजङ्गेन त्रिभिः बाणैः समागतः निजगान अश्वकर्णेन प्रजङ्गं रणमूर्धनि जम्बुमाली रथस्तस्तु रथशक्त्या महाबलः बिभेद समरे क्रुद्धः हनुमन्तं स्तनान्तरे तस्य तं रथमास्ताय हनुमान् मारुतात्मजः प्रममात तलेन आशु सह तेनैव रक्षसा नदन् प्रतपनः घोरः नलं सह अभ्यनुधावत नलः प्रतपनस्य आशु पातयामास चक्षुषी भिन्नगात्रः शरैः तीक्ष्णैः क्षिप्रहस्तेन रक्षसा ग्रसन्तम् इव सैन्यानि प्रगसं वानराधिपः सुग्रीवः सप्तपर्णेन निजगान जवेन च प्रपीड्य शरवर्षेण राक्षसं भीमदर्शनं निजगान विरूपाक्षं शरेण एकेन लक्ष्मणः अग्निकेतुश्च दुर्दर्शः रश्मिकेतुश्च राक्षसः सुप्तघ्नः यज्ञकोपश्च रामं निर्बिबिदुः शरैः तेषां चतुर्णां रामस्तु शिरांसि समरे शरैः क्रुद्धः चतुर्भिः चिच्छेद घोरैः अग्निशिकोपमैः वज्रमुष्टिस्तु मैन्देन मुष्टिना निगतः रणे पपात स रथः स अश्वः पुराट्ठ इव भूतले निकुम्भः तु रणे नीलं नीलाञ्जनचयप्रभं निर्बिभेद शरैः तीक्ष्णैः करैः मेघम् इव अंशुमान् पुनः शरशतेन अथ क्षिप्रहस्तः निशाचरः बिभेद समरे नीलं निकुम्भः प्रजहास च तस्य एव रथचक्रेण नीलः विष्णुरिव आहवे शिरच्चिच्छेद समरे निकुम्भस्य च सारथेः वज्र अशनि संस्पर्शः
द्विविधः अपि अशनिप्रभं जगानगिरिशृङ्गेण मिषतां सर्वरक्षसां द्विविधं वानरेन्द्रं तो द्रुमयोधिनम् आहवे शरैः अशनिसङ्काशैः स विव्याध अशनिप्रभः स शरैः अभिविद्ध अङ्गः द्विविधः क्रोधमूर्छितः सालेन स रथं स अश्वं निजगान अशनिप्रभं विन्द्युन्माली रतस्तस्तु शरैः काञ्चनभूषणैः सुषेणं ताडयामास ननाद च मुहुर्मुहुः तं रथस्थम् अतो दृष्ट्वा सुषेणः वानरोत्तमः गिरिशृङ्गेन मखता रथम् आशु न्यपातयत् लाघवेन तु संयुक्तः विद्युन्माली निशाचरः अपक्रम्य रथात्तूर्णं गता पाणिः शितौ स्थितः ततः क्रोधसमाविष्टः सुषेणः हरिपुङ्गवः शिलां सुमहतीं गृह्य निशाचरम् अभिद्रवत् तम् आपतन्तं गदया विद्युन्माली निशाचरः वक्षसि अभिजगान आशु सुषेणं हरिपुङ्गवं गदाप्रकारं तं घोरम् अचिन्त्य प्लवगोत्तमः तां तूष्णीं पातयामास तस्य उरसि महामृदे शिलाप्रहार अभिहतः विद्युन्माली निशाचरः निष्पृष्टहृदयः भूमौ गत असुः निपपातः एवं तैः वानरैः शूरैः शूराः ते रजनीचराः द्वन्द्वे विमतिताः तत्र दैत्या इव दिवौकसैः बल्लैश्च अन्यैः गदाभिश्च शक्तितोमरसायकैः अपवित्तैश्चापि रथैः तथा साङ्ग्रामिकैः हयैः निहतैः कुञ्जरैर्मत्तैः तथा वानरराक्षसैः चक्राक्षयुगदण्डैश्च भग्नैः धरणिसंसृतैः बभुव आयोधनं घोरं गोमायुगणसेवितं खबन्दानि समुत्पेतुः दिक्षु वानररक्षसां विमर्दे तुमले तस्मिन् देवासुररणोपमे निगण्यमाना हरिपुङ्गवैस्तदा निशाचराः शोणितगन्धमूर्छिताः पुनः सुयुद्धं तरसा समाश्रिताः दिवाकरस्य अस्थमय अभिकाङ्क्षिणः इति श्रीमद्रामायणे वाल्मीकि आदिकाव्ये युद्धकाण्डे 43 सर्गः सीतारामाभ्यां नमः। 44 सर्गः युध्यतामेव तेषां तु तदा वानरराक्षसां रविः अस्तं गतः रात्रिः प्रवृत्ता प्राणहारिणी अन्योन्यं बद्धवैराणां घोराणां जयमिच्छतां सम्प्रवृत्तं निशायुद्धं तदा वानरराक्षसां राक्षसः असि इति हरयः वानरः असि इति राक्षसाः अन्योन्यं समरे जग्नुः तस्मिन् तमसि दारुणे हत धारय च येहि इति कथं विद्रवसि इति च एवं सुतुमुलः शब्दः तस्मिन् सैन्ये तु शुश्रुवे कालाः काञ्चन सन्नाहाः तस्मिन् तमसि राक्षसाः सम्प्रदृश्यन्त शैलेन्द्राः दीप्त ओषधिवना इव तस्मिन् तमसि दुष्पारे राक्षसाः क्रोधमूर्छिताः परिपेतुः महावेगाः भक्षयन्तः प्लवङ्गमान् ते हयान् काञ्चन आपीडान् ध्वजांश्च आशीविशोपमान् आप्लुतदशनैः तीक्ष्णैः भीमकोपाः व्यधारयन् वानरा बलिनः युद्धे अक्षोभयन् राक्षसीं चमूं कुञ्जरान् कुञ्जर आरोहान् पताकाध्वजिनः रथान् चकर्षुश्च ददंशुश्च दशनैः क्रोधमूर्छिताः लक्ष्मणश्चापि रामश्च शरैः आशीविशोपमैः दृश्यानि रक्षांसि प्रवराणि निजग्नतुः तुरंग कुरविध्वस्तं रथनेमि समुत्थितं रुरोध कर्णनेत्राणि युध्यतां धरणीरजः वर्तमाने तथा घोरे संग्रामे लोमहर्षणे रुधिर ओगाः महाघोराः नद्यः तत्र विशुश्रुवुः तथो भेरी मृदङ्गानां पणवानां च निस्वनः शङ्खनेमि स्वनः उन्मिश्रः सम्बभूव अद्भुतोपमः हतानां स्तनमानानां राक्षसानां च निस्वनः शस्तानां वानराणां च सम्बभूव अत्र दारुणः हतैर्वानरमुख्यैश्च शक्तिशूलपरश्वदैः निहतैः पर्वत आकारैः राक्षसैः कामरूपिभिः शस्त्रपुष्पोपहारा च तत्र आसीत् युद्धमेदिनी दुर्ज्ञेया दुर्निवेशा च शोणित अस्रावखर्दमा सा बभूव निशाघोरा हरिराक्षसः हारिणी कालरात्रीव भूतानां सर्वेषां दुरतिक्रमा ततस्ते राक्षसाः तत्र तस्मिन् तमसि दारुणे राममेव अभ्यवर्तन्त सम्मृष्टाः शरवृष्टिभिः तेषाम् आपततां शब्दः क्रुद्धानाम् अपि गर्जताम् उद्वर्थ इव सप्तानां समुद्राणाम् अभूत्स्वनः तेषां रामः शरैषड्भिः
षड्जगान निशाचरान् निमेषान्तरमात्रेण शरैः अग्निशिखोपमैः यज्ञशत्रुश्च दुर्दर्शः पार्श्वमहोदरौ वज्रदंश्रः महाकायः तौ च उभौ शुकसारणौ ते तु रामेण बाणौगैः सर्वं मर्मसु ताडिताः युद्धात् अपसृताः तत्र स अवशेष आयुषः अभवन् निमेषान्तरमात्रेण घोरैः अग्निशिखोपमैः दिशाश्चकार विमलाः प्रदिशश्च महारथः ये तु अन्ये राक्षसा वीराः रामस्य अभिमुखे स्थिताः ते अपि नष्टाः समासाद्य पतङ्गा इव पावकं सुवर्णपुङ्कैः विशिकैः सम्पतद्भिः समन्ततः बभूव रजनी चित्रा खद्योतैरिव शारदी राक्षसानां च निनदैः भैरीणां चैव निस्वनैः सा बभूव निशाघोरा भूयः घोरतरा अभवत् तेन शब्देन महदा प्रवृद्धेन समन्ततः त्रिकूटः कन्दर आकीर्णः प्रव्याहरत् इव अचलः गोलाङ्गूलाः महाकायाः तमसा तुल्यवर्चसः सम्परिष्वज्य बाहुभ्यां भक्षयन् रजनीचरान् अङ्गदस्तु रणे शत्रून् निहन्तुं उपस्थितः रावणीं निजगान आशु सारथिं च हयानपि इन्द्रजित्तु रथं त्यक्त्वा हत अश्वः हतसारथिः अङ्गदेन महाकायः तत्रैव अन्तर्धीयत तत्कर्मवालिपुत्रस्य सर्वे देवाः सहर्षिभिः तुष्टुभुः पूजनार्हस्य तौ च उभौ रामलक्ष्मणौ प्रभावं सर्वभूतानि विदुः इन्द्रजितः युधि ततस्ते तं महात्मानं दृष्ट्वा तुष्टाः प्रदर्शितं ततः प्रहृष्टाः कपयः स सुग्रीव विभीषणाः साधु साधु इति नेदुश्च दृष्ट्वा शत्रुं पराजितम् इन्द्रजित्तु तदा अनेन निर्जितः भीमकर्मणा संयुगे वालिपुत्रेण क्रोधं चक्रे सुदारुणं सो अन्तर्धानगतः पापः रावणी रणकर्षितः ब्रह्मदत्तवरः वीरः राविणः क्रोधमूर्छितः अदृश्यः निशितान् बाणान् मुमोच अशनिर्वर्चसः रामं च लक्ष्मणं चैव घोरैः नागमयैः शरैः बिभेदसमरे क्रुद्धः सर्वगात्रेषु राक्षसः मायया संवृतः तत्र मोहयन् राघवो युधि अदृश्यः सर्वभूतानां कूटयोधी निशाचरः भबन्धशरबन्धेन भ्रातरौ रामलक्ष्मणौ तौ तेन पुरुषव्याघ्रौ क्रुद्धेन आशीविषैः शरैः सहसा अभिहतौ वीरौ तदा प्रेक्षन्त वानराः प्रकाशरूपस्तु यदा न शक्तः तौ बाधितुं राक्षसराजपुत्रः माया प्रयोक्तुं उपजगाम बबन्धतौ राजसुतौ दुरात्मा। इति श्रीमद्रामायणे वाल्मीकि आदिकाव्ये युद्धकाण्डे 44 सर्गः। सीतारामाभ्यां नमः। पञ्चचत्वारिंशत् सर्गः। स तस्य गतिम् अन्विच्छन् राजपुत्रः प्रतापवान् दिदेश अतिबलः रामः दश वानरयूतपान् दौ सुशेषणस्य दायादौ नीलं च प्लवगाधिपम् अङ्गदं वालिपुत्रं च शरभं च तरस्विनं द्विविधं च हनुमन्तं सानुप्रस्थं महाबलं ऋषभं च ऋषभस्कन्दम् आदिदेश परन्तपः ते सम्प्रहृष्टा हरयः भीमान् उद्यम्य पादपान् आकाशं विविशुः सर्वे मार्गमाणा दिशो दश तेषां वेगवतां वेगं इषुभिः वेगवत्तरैः अस्त्रवित् परम अस्त्रस्तु वारयामास रावणिः तं भीमवेगाः हरयः नाराचैः शतविक्षताः अन्धकारे न ददृशुः मेघैः सूर्यमिव आवृतं रामलक्ष्मणयोः एव सर्वदेहविदः शरान् भृशम् आवेशयामास रावणिः समितिञ्जयः निरन्तरशरीरौ तु तौ उभौ रामलक्ष्मणौ क्रुद्धेन इन्द्रजिता वीरौ पन्नगैः शरतां गतैः तयोः शतजमार्गेण सुस्राव रुधिरं बहु तौ उभौ च प्रकाशेते पुष्पितौ इव किंशुकौ ततः पर्यन्तरक्ताक्षौ भिन्न अञ्जनचयोपमः रावणिः भ्रातरौ वाक्यम् अन्तर्धानगतो अब्रवीत् युध्यमानम् अनालक्ष्यं शक्रो अपि त्रिदशेश्वरः द्रष्टुम् आसादितुं वापि न शक्तः किं पुनर्युवां प्रापितौ ईशुजालेन राघवो कङ्कपत्रिना एष रोषपरीतात्मा नयामि यमसाधनम् एवमुक्त्वा तु धर्मज्ञौ भ्रातरौ रामलक्ष्मणौ निर्बिभेद शितैः बाणैः प्रजगर्ष ननाद च भिन्न
श्यामः विस्फार्य विपुलं धनुः भूय एव शरान् घोरान् विससर्ज महामृदे ततो मर्मसु मर्मज्ञः मज्जयन् निशितान् शरान् रामलक्ष्मणयोः वीरः ननाद च मुहुर्मुहुः बद्धौ तु शरबन्धेन तौ उभौ रणमूर्धनि निमेषान्तरमात्रेण न शेकतुः अवेक्षितुं ततो विभिन्न सर्वाङ्गौ शरशल्याचितौ कृतौ ध्वजौ इव महेन्द्रस्य रज्जुमुक्तौ प्रकम्पितौ तौ सम्प्रचलितौ वीरौ मर्मभेदेन कर्षितौ निपेततुः महेश्वासौ जगत्यां जगदीपति तौ वीरशयने वीरौ शयानौ रुद्र उच्चितौ शरवेष्टित सर्वांग आवर्तौ परमपीडितौ न हि अविद्धं तयोः गात्रे बभूव अङ्गुलमात्रं न अनिर्विण्णं न च अध्वस्त आखर अग्रात् अजिग्मगैः तौ तु क्रूरेण निहतौ रक्षसा कामरूपिणा अश्रुक्शुश्रुवुतुः तीव्रं जलं प्रस्रवणौ इव पपात प्रथमं रामः विद्धः मर्मसु मार्गणैः क्रोधात् इन्द्रजिता येन पुरा शक्रः विनिर्जितः रुक्मपुङ्कैः प्रसन्न अग्रैः रजो गतिभिः आशुगैः नाराचैः अर्धनाराचैः बल्लैः अञ्जलिकैरपि विव्याद वत्सदन्तैश्च सिंहदंष्ट्रैः क्षुरैः तथा स वीरशयने शिष्ये अविज्यम् आविद्य कार्मुकं भिन्नमुष्टिपरिणाहं त्रिनतं रुक्मभूषितं बाणपातान्तरे रामं पतितं पुरुषर्षभं स तत्र लक्ष्मणः दृष्ट्वा निराशः जीविते अभवन् रामं कमलपत्राक्षं शरणं रणतोषिणं शुशोच भ्रातरं दृष्ट्वा पतितं धरणीतले हरयश्चापि तं दृष्ट्वा सन्तापं परमं गताः शोकार्ताः चुक्रुषुः घोरम् अश्रुपूरितलोचनाः बद्धौ तु तौ वीरशये शयानौ ते वानराः सम्परिवार्य तस्तुः समागता वायुसुतप्रमुख्याः विषादमार्ताः परमं च जग्मुः इति श्रीमद्रामायणे वाल्मीकि आदिकाव्ये युद्धकाण्डे 45 सर्गः। सीतारामाभ्यां नमः। 46 सर्गः। ततोऽद्यां पृथ्वीं चैव वीक्षमाणावनौकसः ददृशुः सन्ततौ बाणैः भ्रातरौ रामलक्ष्मणौ दृष्ट्वा एव उपरते देवे कृतकर्मणि राक्षसे आजगाम अथ तं देशं स सुग्रीवः विभीषणः नीलश्च द्विविधः मैन्दः सुषेणः कुमुद अङ्गदः तूर्णं हनुमता सार्धम् अन्वशोचन्त राघवौ अचेष्टौ मन्दनिश्वासौ शोणितेन परिप्लुतौ शरजाल आचितौ स्तब्धौ शयानौ शरतल्पगौ निःश्वसन्तौ यथा सर्पौ निश्चेष्टौ मन्दविक्रमौ रुधिरस्रावदिग्धाङ्गौ तपनीयौ इव ध्वजौ तौ वीरशयने वीरौ शयानौ मन्दचेष्टितौ दूतपैः स्वैः परिवृतौ बाष्पव्याकुललोचनैः राघवौ पतितौ दृष्टा शरजालसमन्वितौ बभूवुः व्यथिताः सर्वे वानराः स विभीषणाः अन्तरिक्षं निरीक्षन्तः दिशः सर्वाश्च वानराः न च एनं मायया चन्नं ददृशु रावणिं रणे तां तु माया प्रतिच्छन्नं मायया एव विभीषणः वीक्षमाणः ददर्श अग्रे भ्रातुः पुत्रम् अवस्थितं तम् अप्रतिमकर्माणम् अप्रतिद्वन्द्वम् आहवे ददर्श अन्तर्हितं वीरं वरदानात् विभीषणः तेजसा यशसा चैव विक्रमेण च संयुतः इन्द्रजित्तु आत्मनः कर्म तौ शयानौ समीच्य च उवाच परमप्रीतः हर्षयन् सर्वराक्षसान् दूषणस्य च हन्तारौ करस्य च महाबलौ साधितौ मामकैः बाणैः भ्रातरौ रामलक्ष्मणौ न इमौ मोक्षयितुं शक्यौ एतस्मात् इषुबन्धनात् सर्वैः अपि समागम्य ऋषिसङ्गैः सुरासुरैः यत्कृते चिन्तयानस्य शोकार्तस्य पितुर्मम अस्पृष्ट्वा शयनं गात्रैः स्त्रियामा याति शर्वरी कृष्णा इयं यत्कृते लङ्का नदी वर्षासु इव आकुला सो अयं मूलहरो अनर्थः सर्वेषां शमितः मया रामस्य लक्ष्मणस्य एव सर्वेषां च वनौकसां विक्रमा निष्फलाः सर्वे यथा शरदितो यदा एवमुक्त्वा तु तान् सर्वान् राक्षसान् परिपश्यतः यूथपान् अपि तान् सर्वान् ताडयत् स च रावणिः नीलं नवभिः आहत्य मैन्दं स द्विविधं तथा त्रिभिः
अमित्रग्रह तताप परम इषुभिः जाम्बवन्तं महेश्वासः विद्वा बाणेन वक्षसि हनुमतः वेगवतः विससर्ज शरान् दश गवाक्षं शरभं चैव तौ अपि अमितविक्रमौ द्वाभ्यां महावेगः विव्याध युधिरावणिः गोलुङ्गल ईश्वरं चैव वालिपुत्रम् अथ अङ्गदं विव्याध बहुभिः बाणैः त्वरमाणः अथ राविणिः तान् वानरवरान् विद्वा शरैः अग्निशिकोपमैः ननाद बलवान् तत्र महासत्त्वः स रावणिः तान् अर्दयित्वा बाणओगैः त्रासयित्वा च वानरान् प्रजगास महाबाहुः वचनं च इदम् अब्रवीत् शरबन्धेन घोरेण मया बद्धौ च मुमुखे सहितो भ्रातरौ एतौ निशामयत राक्षसाः एवमुक्तास्तु ते सर्वे राक्षसाः कूटयोधिनः परं विस्मयमापन्नाः कर्मणा तेन हर्षिताः विनेदुश्च महानादान् सर्वे ते जलदोपमाः हतः राम इति ज्ञात्वा रावणीं अपूजयन् निष्पन्दौ तु तदा दृष्ट्वा भ्रातरौ रामलक्ष्मणौ वसुधायां निश्वासौ हतौ इति अन्वमन्यथ हर्षेण तु समाविष्टः इन्द्रजित् समितिञ्जयः प्रविवेश पुरीं लङ्कां हर्षयन् सर्वनैऋतान् रामलक्ष्मणयोः दृष्ट्वा शरीरे सायकैः चिते सर्वाणि च अंग उपांगानि सुग्रीवं भयमाविशत् तम् उवाच परित्रस्तं वानरेन्द्रं विभीषणः स बाष्पवदनं दीनं शोकव्याकुललोचनम् अलं त्रासेन सुग्रीव बाष्पवेगः निगृह्यताम् एवं प्रायाणि प्रयुद्धानि विजयो नास्ति नैष्टिकः स भाग्यशेषता अस्माकं यदि वीर भविष्यति मोहम् एतौ प्रहास्यते महात्मानो महाबलौ पर्यवस्थापय आत्मानम् अनाथं मां च वानर सत्यधर्म अभिरप्तानां नास्ति मृत्युकृतं भयम् एवमुक्त्वा ततस्तस्य जलक्लिन्नेन पाणिना सुग्रीवस्य शुभे नेत्रे प्रममार्ज विभीषणः ततः सलिलमादाय विद्यया परिजप्य च सुग्रीवनेत्रे धर्मात्मा प्रममार्ज विभीषणः विमृज्य वदनं तस्य कपिराजस्य धीमतः अब्रवीत काल संप्राप्तम् असंभ्रान्तम् इदं वचः न कालः कपिराजेन्द्र वैक्लव्यम् अवलम्बितुम् अतिस्नेहो अपि काले अस्मिन् मरणाय उपकल्पते तस्माद् उत्सृज्य वैक्लव्यं सर्वकार्यविनाशनं हितं रामपुरोगाणां सैन्यानाम् अनुचिन्तय अथवा रक्षतां ग्रामः यावत् संज्ञा विपर्ययः लब्धसंज्ञौ हि काकुस्थौ भयं न व्यपनेष्यतः न एतत् किंचन रामस्य न च रामो मुमूर्षति न हि एनं हास्यते लक्ष्मीः दुर्लभाया गत आयुषां तस्माद् आश्वासय आत्मानं बलं च आश्वासय स्वकं यावत् सैन्यानि सर्वाणि पुनः संस्थापयामि अहम् एते हि फुल्लनयनाः त्रासात् आगत साध्वसाः कर्णे कर्णे प्रकथिताः हरयः हरिसत्तमः मां तु दृष्ट्वा प्रदामन्तम् अनेकं सम्प्रहर्षितं त्यजन्तु हरयः त्रासं पूर्वाम् इव स्रजं समाश्वास्य तु सुग्रीवं राक्षसेन्द्रः विभीषणः विधृतं वानर अनेकं तत् समाश्वासयत् पुनः इन्द्रजितो महामायः सर्वसैन्यसमावर्तकः विवेशनगरीं लङ्कां पितरं च अभ्युपगमत् तत्र रावणमासाद्य अभिवाद्य कृत अञ्जलिः आचचक्षे प्रियं पित्रे निगतौ रामलक्ष्मणौ उत्पपात ततो हृष्टः पुत्रं च परिशस्वजे रावणः राक्षसां मध्ये श्रुत्वा शत्रुनिपातितौ उपाग्राय च तं मूर्ध्नि पप्रच्छ प्रीतमानसः पृच्छते च यथावृत्तं पित्रे तस्मै न्यवेदयत् यदा तौ शरबन्धेन निश्चेष्टौ निष्प्रभौ कृतौ सहर्षवेग अनुगत अन्तरात्मा श्रुत्वा गिरं तस्य महारथस्य जगौ ज्वरं दाशरथेः समुत्तं प्रहृष्टवाच अभिनन्दपुत्रं यथा श्रीमद्रामायणे वाल्मीकि आदिकाव्ययुद्धकाण्डे 44 सर्गः सीतारामाभ्यां नमः 47 सर्गः तस्मिन् प्रविष्टे लङ्कायां कृतार्थे रावणात्मजे राघवं परिवार्य अथ ररक्षुः वानरर्षभाः हनुमानङ्गदः नीलः सुषेणः कुमुदः नलः गजः गवाक्षः गवयः शरभः गन्धमादनः जाम्बवान् ऋषभः स्कन्दः रम्भः शतबलिः पृथुः व्यूढ अनीकाश्च एताश्च द्रुमान् आधाय सर्वतः वीक्षमाणाः दिशः सर्वाः तिर्यग् ऊर्ध्वं च वानराः तृणेषु अपि च चेष्टत्सु राक्षसा इति मेनिरे रावणश्चापि संहृष्टः विसृज्य इन्द्रजितं सुतम् आजुहाव ततः सीता रक्षणी राक्षसीः तदा
राक्षस्यः त्रिजटा चापि शासनात् तम् उपस्थिताः ताः उवाच ततो हृष्टाः राक्षसीः राक्षसाधिपः हतौ इन्द्रजित् आख्यात वैदेह्याः रामलक्ष्मणौ पुष्पकं तत् समारोप्य दर्शयद्वं रणे हतौ यद् आश्रयात् अवष्टब्धा न इयं माम् उपतिष्ठते सः अस्याः भर्ता सः भ्रात्रा निकटः रणमूर्धिनी निर्विशङ्का निरुद्विग्ना निरपेक्षा च मैथिली माम् उपस्थास्यते सीता सर्वाभरणभूषिता अद्य कालवशं प्राप्तं रणे रामं स लक्ष्मणम् अवेक्ष्य विनिवृत्ता सा च अन्यं गतिम् अपश्यति अनपेक्षा विशालाक्षी माम् उपस्थास्यते स्वयं तस्य तद्वचनं श्रुत्वा रावणस्य दुरात्मनः राक्षस्यः तथा इति उक्त्वा जग्मुः वै यत्र पुष्पकं ततः पुष्पकमादाय राक्षसः रावण आज्ञया अशोकवनिकास्थां तां मैथिलीं सम् उपानयन्तम् आदायतु राक्षसः भर्तृशोकपराजितां सीताम् आरोपयामासुः विमानं पुष्पकं ततः पुष्पकम् आरोप्य सीतां त्रिजटा सह जग्मुः दर्शयितुं तस्यै राक्षसः रामलक्ष्मणौ रावणश्चारयामास पताकाध्वजमालिनीं प्रघोषयत हृष्टश्च लङ्कायां राक्षसेषु राघवः लक्ष्मणश्चैव हतौ इन्द्रजितारणे विमानेन अपि गत्वा तु सीता त्रिजटया सह ददर्श वानराणां तु सर्वं सैन्यं निपातितं प्रहृष्टमनश्चापि ददर्श पिशिताशनान् वानरश्च अधिदुःखार्तान् रामलक्ष्मणपार्श्वतः ततः सीता ददर्श उभौ शयानौ शरतल्पकौ लक्ष्मणं चैव रामं च विसज्ञौ शरपीडितौ विध्वस्तकवचौ वीरौ विप्रविद्धशरासनौ सायकैश्चिन्न सर्वाङ्गौ शरस्तम्भमयौ क्षितौ तौ दृष्ट्वा भ्रातरौ तत्र प्रवीरो पुरुषशभौ शयानो पुण्डरीकाक्षौ कुमारो इव पावकी शरतल्पगतौ वीरो तथा अभूतौ नरऋषभौ दुःखार्ता करुणां सीता सुभृशं विललापः भर्तारमनवद्याङ्गी लक्ष्मणं च असितेक्षणा प्रेक्ष्य पांसुषु चेष्टन्तौ रुरोध जनकात्मजा स बाष्पशोकाभिगता समीक्ष्य तौ भ्रातरौ देवसुतप्रभावौ वितर्कयन्ति निधनन्तयोः सा दुःखान्विता वाक्यमिदं जगाद इति श्रीमद्रामायणे वाल्मीकि आदिकाव्ये युद्धकाण्डे 47 सर्गः सीतारामाभ्यां नमः। 48 सर्गः भ्रातरं निकटं दृष्ट्वा लक्ष्मणं च महाबलं विललापभृशं सीता करुणं शोककर्षिता ऊचुः लाक्षणिका ये मां पुत्राणि अविधवा इति च ते अद्य सर्वे हते रामे ज्ञानिनः अनृतवादिनः यज्वरः महर्षीं ये मामूचुः पत्नीं च सत्रिणः ते अद्य सर्वे हते रामे ज्ञानिनः अनृतवादिनः वीरपार्थिवपत्नीनां ये विदुः भर्तृपूजितां ते अद्य सर्वे हते रामे ज्ञानिनः अनृतवादिनः ऊचुः संश्रवणे ये मां द्विजाः कार्तान्तिकाः शुभां ते अद्य सर्वे हते रामे ज्ञानिनः अनृतवादिनः इमानि खलु पद्मानि पादयोर्वै कुलस्त्रियः आदिराज्य अभिषिच्यन्ते नरेन्द्रैः पतिभिः सह वैदव्यं यान्ति यैः नार्यः अलक्षणैः भाग्यदुर्लभाः न आत्मस्थानि पश्यन्ति हतलक्षणा सत्यनामानि पद्मानि स्त्रीणाम् उक्तानि लक्षणैः तानि अद्य निगते रामे विततानि भवन्ति मे केशाः सूक्ष्माः समाः नीलाः भ्रुवौ च असंहते मम वृत्ते च अरोमके जङ्गे दान्ताश्च अविरला मम शङ्के नेत्रे करौपादौ गुल्फौ ऊरु समौचिता अनुवृत्तनखाः त्रिग्धाः समाश्च अङ्गुल्यः मम स्तनौ च आविरलौ पीनौ मामकौ मग्नचूचुकौ मग्नाच्च उत्सेदनी नाभिः पार्श्व उरस्कं च मेचितं मम वर्णः मणिनिभः मृदूनि अङ्गरुहाणि च प्रतिष्ठितां द्वादशभिः माम् ऊचुः शुभलक्षणां समग्रयवम् अछिद्रं पाणिपादं च वर्णवत् मन्दस्मिता इति एव च मां कन्या लाक्षणिका विदुः अधिराजे अभिषेकः मे ब्राह्मणैः पतिना सह कृतान्तकुशलैः उक्तं तत्सर्वं विदतीकृतं शोधयित्वा जनस्थानं प्रवृत्तिम् उपलभ्य च तीर्त्वा सागरमक्षोभ्यं भ्रातरौ गोष्पते हतौ ननु वारुणं
आग्नेयम् ऐन्द्रं वायव्यमेव च अस्त्रं ब्रह्मशिरश्चैव राघवो प्रत्यपद्यत अदृश्यमानेन रणे मायया वासवोपमौ मम नाथौ अनाथायाः निगतौ रामलक्ष्मणौ न हि दृष्टिपथं प्राप्य राघवस्य रणे रिपुः जीवन् प्रति निवर्तेत यद्यपि स्यात् मनोजवः न कालस्य अतिभारो अस्ति कृतान्तश्च सुदुर्जयः यत्र रामः सह भ्रात्रा शेते युधि निपातितः न शोचामि तथा रामं लक्ष्मणं च महारथं न आत्मानं जननी चापि यथा श्वश्रूं तपस्विनी सा तु चिन्तयते नित्यं समाप्तव्रतम् आगतं कथा द्रक्ष्यामि सीतां च लक्ष्मणं च स राघवं देवयमानां तां राक्षसी त्रिजटा अब्रवीत् मा विषादं कृता देवी भर्ता अयं तव जीवति कारणानि च वक्ष्यामि महान्ति सदृशानि च यथा इमौ जीवतः देवी भ्रातरौ रामलक्ष्मणौ न हि कोपपरीतानि पर्युत्सुकानि च भवन्ति युधि योधानां मुखानि निहते पथौ इदं विमानं वैदेही पुष्पकं नामतः दिव्यं त्वां धारयेत् न इदं यदि एतौ गतजीवितौ हतवीरप्रधानाः हि गत उत्साह निरुद्यमाः सेना भ्रमति संकेषु हतकर्णेव नौः जले इयं पुनः असम्भ्रान्ताः निरुद्विग्नाः तपस्विनी सेना रक्षति काकुस्थौ मया प्रीत्या निवेदितौ सा त्वं भव सुविस्रब्धा अनुमानैः सुकोदयैः अहतौ पश्य काकुस्थौ स्नेहात् एतद्ब्रवीमि ते अनृतं न उक्तपूर्वं मे न च वक्ष्यामि मैथिली चारित्रसुखशीलत्वात् प्रविष्टासि मनो मम न इमौ शक्यो रणे जेतुं स इन्द्रैरपि सुरासुरैः तादृशं दर्शनं दृष्ट्वा मया च उदीरितं तव इदं तु सुमहच्चित्रं शरैः पश्यस्व मैथिली विसज्ञौ पतितौ एतौ नैव लक्ष्मीः विमुञ्चति प्रायेण गतसत्त्वानां पुरुषाणां गत आयुषां दृश्यमानेषु वक्त्रेषु परं भवति वैकृतं त्यज शोकं च दुःखं च मोहं च जनकात्मजे रामलक्ष्मणयोः अर्थे न अद्य शक्यम् अजीवितुं श्रुत्वा तो वचनं तस्याः सीता सुरस्तुतोपमा कृताञ्जलिः उवाच इमाम् एवम् अस्तु इति मैथिली विमानं पुष्पकं तत्तु सन्निवर्त्य मनोजवं दीना त्रिजटया सीता लङ्कामेव प्रवेशिता ततस्त्रिजटया सार्धं पुष्पकात् अवरुह्य च अशोकवनिकाम् एव राक्षसीभिः प्रवेशिता प्रविश्य सीता बहुवृक्षखण्डां तां सुराक्षसेन्द्रस्य विकारभूमिं सम्प्रेक्ष्य सञ्चित्य च राजपुत्रौ परं विषादं समुपजगाम इति श्रीमद्रामायणे वाल्मीकि आदिकाव्ये युद्धकाण्डे 48 सर्गः सीतारामाभ्यां नमः। 49 सर्गः घोरेण शरबन्धेन बद्धौ दशरथात्मजौ निःश्वसन्तौ तथा यथा नागौ शयानौ रुधिर उच्चितौ सर्वे ते वानरश्रेष्ठाः स सुग्रीव महाबलाः परिवार्य महात्मानौ तस्तुः शोकपरिप्लुताः। एतस्मिन्नन्तरे रामः प्रत्यबुध्यथ वीर्यवान् स्थिरत्वात् सत्त्वयोगात् च शरैः सन्धानितः अपि सन् ततो दृष्ट्वा सुरुधिरं निषण्णं गाढम् अर्पितं भ्रातरं दीनवदनं पर्यदेवयत् आतुरः किं नो मे सीतया सकार्यं लब्धया जीवितेन वा शयानं यो अद्य पश्यामि भ्रातरं युधि निर्जितं शक्या सीता समानारी मर्त्यलोके विचिन्वता न लक्ष्मणसमो भ्राता सचिवः साम्परायिकः परित्यक्ष्यामि अहं प्राणान् वानराणां तु पश्यतां यदि पञ्चत्वमापन्नः सुमित्रानन्दवर्धनः किं नु वक्ष्यामि कौसल्या मातरं किं नु कैकेयीं कथम् अम्बां सुमित्रां च पुत्रदर्शनलालसां विवत्सां वेपमानां च वेपन्तीं कुररीमिव कथम् आश्वासयिष्यामि यदि यास्यामि तं विना कथं वक्ष्यामि शत्रुघ्नं भरतं च यशस्विनं मया सह वनं यातः विना तेन अहम् आगतः उपालम्बं न शक्ष्यामि सोढुम् अम्बा सुमित्रया इह एव देहं त्यक्ष्यामि न हि जीवितुम् उत्सहे दिङ् मां दुष्कृतकर्माणम् अनार्यं यत्कृते हि असौ लक्ष्मणः पतितः शेते शरतल्पे गत असुवत् त्वं नित्यं सुविषण्णं माम् आश्वासयसि लक्ष्मण गत असुः न अद्य शक्तो असि माम् आर्तम् अभिभाषितुं येन अद्य बहवः युद्धे निहताः राक्षसाः क्षितौ तस्याम् एव अद्य शूरः त्वं
शेषे विनिहतः शरैः शयानः शरतल्पे अस्मिन् स शोणितपरिसृतः भारभूतः ततोभासि भास्करो अस्थम् इव व्रजन् बाण अभिहत मर्मत्वात् न शक्नोषि इह भाषितुं रुजा च अब्रुवतः यस्य दृष्टिः अरागेण सूच्यते यस्य दृष्टि रागेण सूच्यते यथैव मां वनं यान्तम् अनुयातः महादितिः अहमपि अनुयास्यामि तथैव येनं यमक्षयम् इष्टबन्धु जनक नित्यं मां च नित्यम् अनुव्रतः इमाम् अद्य गतो अवस्थां मम अनार्यस्य दुर्नयैः सुरुष्टेन अपि वीरेण लक्ष्मणेन न संस्मरे परुषं विप्रियं चापि श्रावितं तु कदाचन विससर्ज एकवेगेन पञ्चबाणशतानि यः इषु अस्त्रेषु अधिकः तस्मात् कार्तवीर्याच्च लक्ष्मणः अस्त्रैः अस्त्राणि योहन्यात् शक्रस्यापि महात्मनः सः अयम् ऊर्व्यां हतः शेते महा अर्कशयन उचितः तत्तु मिथ्या प्रलप्तं मां प्रदक्ष्यति न संशयः यन्मया न कृतः राजा राक्षसानां विभीषणः अस्मिन् मुहूर्ते सुग्रीव प्रतियातुम् इतः अर्हसि मत्वा हीनं मया राजन् रावणः अभिभविष्यति अंगदं तु पुरस्कृत्य स सैन्यं स परिच्छदं सागरं तर सुग्रीव नीलेन च नलेन च कृतं हि सुमहत्कर्म यद् अन्यैः दुष्करं रणे ऋक्षराजेन तुष्यामि गोलाङ्गूल अधिपेन च अंगदेन कृतं कर्म महिन्देन द्विविधेन च युद्धं केसरिनासंख्ये घोरं सम्पातिना कृतं गवयेन गवाक्षेन शरभेण गजेन च अन्यैश्च हरिभिः युद्धं मदर्थे त्यक्तजीवितैः न च अतिक्रमितुं शक्यं दैवं सुग्रीवमानुषैः यत्तु शक्यं वयस्येन सुहृदा वा परं मम कृतं सुग्रीव तत्सर्वं भवता धर्मभीरुणा मित्रकार्यं कृतमिदं भवद्भिः वानरश्रवाः अनुज्ञाता मया सर्वे यथा इष्टं गन्तुमर्हत शुश्रूः तस्य ये सर्वे वानराः परिदेवितं वर्तयाञ्चक्रिरे अश्रूणि नेत्रैः कृष्ण इतरेक्षणाः ततः सर्वाणि अनेकानि स्थापयित्वा विभीषणः आजगाम गदापाणिः त्वरितं यत्र राघवः तं दृष्ट्वा त्वरितं यान्तं नीलाञ्जनचयोपमं वानराद्दुद्रुवुः सर्वे मन्यमानास्तु रावणिम् इतः श्रीमद्रामायणे वाल्मीकि आदिकाव्ये युद्धकाण्डे 49 सर्गः सीतारामाभ्यां नमः 50 सर्गः अथ उवाच महातेजा हरिराजः महाबलः किमियं व्यथिता सेना मूढवाता इव नौहूजले सुग्रीवस्य वचः श्रुत्वा वालिपुत्रः अंगदो अब्रवीत् न त्वं पश्यसि रामं च लक्ष्मणं च महारथं शरजालचितौ वीरौ उभौ दशरथात्मजौ शरतल्पे महात्मानो शयानो रुद्र उच्चितौ अथ अब्रवीत् वानरेन्द्रः सुग्रीवः पुत्रमङ्गदं न अनिमित्तम् इदं मन्ये भवितव्यं भयेन तो विषण्णवदना हि एते त्यक्तप्रहरणाः दिशः पलायन्ते अत्र हरयः त्रासात् उत्फुल्ललोचनाः अन्योन्यस्य न लज्जन्ते न निरीचन्ति पृष्ठतः विप्रकर्षन्ति च अन्योन्यं पतितं लङ्घयन्ति च एतस्मिन्नन्तरे वीरः गदापाणिः विभीषणः सुग्रीवं वर्धयामास राघवं च जय आशिषा विभीषणं च सुग्रीवः दृष्ट्वा वानरभीषणं ऋक्षराजं महात्मानं समीपस्थम् उवाचः विभीषणो अयं सम्प्राप्तः यं दृष्ट्वा वानरषभाः द्रवन्ति आयतसन्त्रासाः रावण आत्मजशङ्कया शीघ्रमेतान् सुसन्त्रस्तान् बहुधा विप्रधावितान् पर्यवस्थापय आख्याहि विभीषणम् उपस्थितं सुग्रीवेण एव मुक्तस्तु जाम्बवान् च पार्थिवः वानरान् सान्त्वयामास सन्निवर्त्य प्रधावतः ते निवृत्ताः पुनः सर्वे वानराः त्यक्तसाध्वसाः ऋक्षराजवचः श्रुत्वा तं च दृष्ट्वा विभीषणस्तु रामस्य दृष्ट्वा गात्रं शरैः चितं लक्ष्मणस्य तु धर्मात्मा बभूव व्यतीतः तथा जलक्लिन्नेन हस्तेन तयोः नेत्रे विमृज्य च शोकसम्पीडितमना रुरोध विललाप च इमौ तौ सत्त्वसम्पन्नौ विक्रान्तौ प्रियसंयुगौ इमाम् अवस्थां गमितौ राक्षसैः कूटयोधिभिः भ्रातृपुत्रेण च एतेन दुष्पुत्रेण दुरात्मना राक्षस्याः जिह्मया बुद्ध्या वञ्चितौ ऋजुविक्रमौ शरैः इमौ अलं विद्धौ रुधिरेण सम उच्चितौ वसुधायाम् इमौ सुप्तौ दृश्येते शल्यकौ इव ययो वीर्यम् उपाश्रित्य प्रतिष्ठा काङ्क्षिता मया
तौ इमौ देहनाशाय प्रसूतौ पुरुषशवौ जीवन् अद्य विपन्नो अस्मि नष्टराज्य मनोरथः प्राप्तप्रतिज्ञश्च रिपुः स कामः रावणः कृतः एवं विलपमानं तं परिषुज्य विभीषणं सुग्रीवः स तु सम्पन्नः हरिराजः अब्रवीतिदं राज्यं प्राप्स्यसि धर्मज्ञ लङ्कायां न इह संशयः रावणः सह पुत्रेण स्वकामं न इह लप्स्यते गरुड अधिष्ठितौ एतौ उभौ राघवलक्ष्मणौ त्यक्त्वा मोहं वदिष्येते स गणं रावणं रणे तम् एवं सान्तयित्वा तु समाश्वास्य तु राक्षसं सुषेणं श्वशुरं पार्श्वे सुग्रीवः तम् उवाचः सह शूरैः हरिगणैः लब्धसज्ञौ अरिन्दमौ गच्छ त्वं भ्रातरौ गृह्य किष्किन्धां रामलक्ष्मणौ अहं तु रावणं हत्वा स पुत्रं सह बान्धवं मैथिलीम् आनयिष्यामि शक्रः नष्टाम् इव श्रियं श्रुत्वा एतद् वानरेन्द्रस्य सुषेणः वाक्यमब्रवीत् देवासुरं महायुद्धम् अनुभूतं पुरातनं तदा स्म दानवाः देवान् शरसम्पर्शकोविदान् निजगुणुः शस्त्रविदुषः चादयन्तः मुहुर्मुहुः तान् आर्तान् नष्टसज्ञांश्च गत असूंश्च बृहस्पतिः विद्याभिः मन्त्रयुक्ताभिः ओषधिभिः चिकित्सति तानि औषधानि आनयितुं क्षीरोदं यान्तु सागरं जवेन वानराः शीघ्रं सम्पाति पनस आदयः हरयः तु विजानन्ति पार्वती ते महौषधी सञ्जीवकरणीं दिव्यां विशल्यां देवनिर्मितां चन्द्रश्च नाम द्रोणश्च क्षीरोदे सागरोत्तमे अमृतं यत्र मथितं तत्र ते परम औषधी तौ तत्र विहितौ देवैः पर्वतौ तौ महा उददौ अयं वायुसुतः राजन् हनुमान् तत्र गच्छतु एतस्मिन्नन्तरे वायुः मेघाश्च अपि स विद्युतः पर्यस्य सागरेतोऽयं कम्पयन्निव पर्वतान् महता पक्षवातेन सर्वद्वीप महाद्रुमाः निपेतुः भग्नविटपाः सलिले लवणाम्बसि अभवन् पन्नगाः त्रस्ताः भोगिनः तत्र वासिनः शीघ्रं सर्वाणि यादांसि जग्मुश्च लवणार्णवं ततो मुहूर्तात् गरुडं वैनतेयं महाबलं वानरा ददृशुः सर्वे ज्वलन्तम् इव पावकं तम् आगतम् अभिप्रेक्ष्य नागाः ते विप्रदुद्रुवुः यैस्तु तौ पुरुषौ बद्धौ शरभूतैः महाबलैः ततः सुपर्णः काकुस्थौ स्पृष्ट्वा प्रत्यभिनन्द्य च विममर्श च पाणिभ्यां मुखे चन्द्रसमप्रभे वैनतेयेन संस्पृष्टाः तयोः संरुरुः वर्णाः सुवर्णे च तनुसिद्धे तयोः आशु बभूवतुः तेजो वीर्यं बलं च ओजः उत्साहश्च महागुणाः प्रदर्शनं च बुद्धिश्च स्मृतिश्च द्विगुणा तयोः तौ उत्थाप्य महातेजाः गरुडः वासवोपमौ उभौ च सस्वजे हृष्टः रामश्च एनम् उवाचः भवत्प्रसादात् व्यसनं रावणि प्रभवं महत् उपायेन व्यतिक्रान्तौ शीघ्रं च बलिनौ कृतौ यथा तातं दशरथं यथा अजं च पितामहं तथा भवन्तम् आसाद्य हृदयं मे प्रसीदति को भवान् रूपसम्पन्नः दिव्यस्रग् अनुलेपनः वसानः विरजे वस्त्रे दिव्याभरणभूषितः तमुवाच महातेजा वैनतेयः महाबलः पतत्रिराजः प्रीतात्मा हर्षपर्याकुल ईक्षणम् अहं सकाते काकुस्थ प्रियः प्राणो बहिश्चरः गरुत्मानिः सम्प्राप्तः युवयोः साह्यकारणात् असुरा वा महावीर्या दानवा वा महाबलाः सुराश्चापि स गन्धर्वाः पुरस्कृत्य शतक्रतुं न इमं मोक्षयितुं शक्ताः शरबन्धं सुदारुणं मायाबलात् इन्द्रजिता निर्मितं क्रूरकर्मणा एते नागाः काद्रवेयाः तीक्ष्णदंशाः विष उल्बणाः रक्षो माया प्रभावेण शरभूताः त्वद् आश्रयाः स भाग्यश्च असि धर्मज्ञ राम सत्यपराक्रम लक्ष्मणेन सकभ्रात्रा समरे रिपुघातिना इमं श्रुत्वा तु वृत्तान्तं त्वरमाणः अहमागतः सहसा एव आवयोः स्नेहात् सखित्वम् अनुपालयन् मोक्षितौ च महाघोरात् अस्मात् सायकबन्धनात् अप्रमादश्च कर्तव्यः युवाभ्यां नित्यमेव हि प्रकृत्या राक्षसाः सर्वे सङ्ग्रामे कूटयोधिनः शूराणां शुद्धभावानां भवताम् आर्जवं बलं तन्न विश्वसनीयं वः राक्षसानां रणाजिरे एतेन एव उपमानेन नित्यं जिह्मा
हि राक्षसाः एवमुक्त्वा तदा रामं सुपर्णः स महाबलः परिष्वज्य च सुस्निग्धम् आप्रष्टुम् उपचक्रमे सखे राघव धर्मज्ञ रिपूणाम् अभिवत्सल अभ्यज्ञातुम् इच्छामि गमिष्यामि यथा सुखं न च कौतूहलं कार्यं सखित्वं प्रति राघव कृतकर्मा रणे वीर सखित्वं प्रतिवेत्स्यसि बालवृद्ध अवशेषान्तो लङ्कां कृत्वा शर ऊर्मिभिः रावणं तु रिपुं सीतां त्वम् उपलप्स्यसे इत्येव मुक्त्वा वचनं सुपर्णः शीघ्रविक्रमः रामं च नीरुजं कृत्वा मध्ये तेषां मनोगसां प्रदक्षिणं ततः कृत्वा परिष्वज्य च वीर्यवान् जगम् आकाशमाविश्य सुपर्णः पवनो यथा नीरुजौ राघवौ दृष्ट्वा ततो वानरयूतपाः सिंहनादं तथा नेदुः लाङ्गूलं दुदुश्च ते ततो बेरीः समाजग्नुः मृदङ्गांश्चापि अवादयन् दद्मुः शङ्कान् सम्प्रकृष्टाः ज्वलन्ति अपि यथा पुरम् अपरे स्फोट्य विक्रान्ताः वानरा नगयोधिनः द्रुमानुत्पाट्य विविधान् तस्तुः शतसहस्रशः विसृज्यन्तः महानादान् त्रासयन्तः निशाचरान् लङ्काद्वाराणि उपाजग्मुः योद्धुकामाः प्लवङ्गमाः तेषां सुभीमस्तुमुलः निनादः बभूव शाखामृगयूतपानां क्षये निदागस्य यथा गणानां नादः सुभीमः नदतां निशीते इति श्रीमद्रामायणे वाल्मीकि आदिकाव्ये युद्धकाण्डे 50 सर्गः सीतारामाभ्यां नमः।